श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अथ 32ोऽध्यायः மூன்றாவது சர்க்கம் 32வது அத்தியாயம் தூம மார்க்கம் அர்ச்சிராதி மார்க்கங்களில் செல்வோரின் நிலையும் பக்தி யோகத்தின் பெருமையும். கபில உவாச்ச அதயோ கிருஹமேதீயான் தர்மானேவாவசன் கிருஹே காமமர்த்தஞ்ச தர்மான் ஸ்வாந்தோக்தி பூயப் பிபர்த்திதான் சச்சாபி பகவத் தர்மாத் காமமூடப் பராங்முகः யஜதே क्रतुभिर्देवान् पितॄंश्च श्रद्धयान् वितः तच्छ्रद्धयाक्रान्तमतिः पितृदेवव्रतः पुमान् गत्वा चान्द्रमसं लोकं सोमपाः पुनरेष्यति यदा चाहीन्द्रशय्यायां शेते नन्दासनो हरिः तदा लोकालयं यान्ति तयेते गृहमेधिनां ये स्वधर्मान् न दुह्यन्ति धीराः कामार्थहेतवे निस्सङ्गान्यस्तकर्माणः प्रशान्ता शुद्धचेतसः निवृत्तिधर्मनिरता निर्ममा निरहङ्कृताः स्वधर्माख्येन सत्त्वेन परिशुद्धेन चेतसा सूर्यद्वारेण ते यान्ति पुरुषं विश्वतोमुखं परावरेशं प्रकृतिम् अस्योत्पत्त्यन्तभावनं विपराधावसानेयः प्रलयो ब्रह्मणस्तु ते तावदत्यासते लोकं परस्य परचिन्तकाः क्ष्माम्भो अनलानिलवियन्मन इन्द्रियार्थ भूतादिभिः परिवृतं प्रतिसञ्जिगीर्षुः अव्याकृतं विशति यर्हि गुणत्रयात्मा कालं पराख्यमनुभूय परस्वयंभूः एवं परेत्य भगवन्तमनुप्रविष्टा ये योगिनो जितमरुन्मनसो विरागाः तेनैव साकममृतं पुरुषं पुराणं ब्रह्मप्रदानमुपयान्त्यगताभिमानाः अततं सर्वभूतानां हृत्पद्मेषु कृतालयं श्रुतानुभावं शरणं व्रजभावेन भामिनी आद्यस्थिरचराणां यो वेदगर्भः सहर्षिभिः योगेश्वरैः कुमाराद्यैः सिद्धैर्योगप्रवर्तकैः भेददृष्ट्याभिमानेन निस्सङ्गेनापि कर्मणा कर्तृत्वासगुणं ब्रह्म पुरुषं पुरुषर्षभं ससंसृत्य पुनः काले कालेनेश्वरमूर्तिना जाते गुणव्यतिकरे यथा पूर्वं प्रजायते ऐश्वर्यं पारमेष्ट्यं च तेऽपि धर्मविनिर्मितं निषेव्य पुनरायान्ति गुणव्यतिकरे सति एत्विहासक्तमनसः कर्मसु श्रद्धयान्विताः कुर्वन्त्यप्रतिषिद्धानि नित्यान्यपि च कृत्स्नशः रजसा कुण्ठमनसः कामात्मानो जितेन्द्रियाः पितॄन् यजन्त्यनुदिनं गृहेष्वभिरताशयाः त्रैवर्गिकास्ते पुरुषा विमुखा हरिमेधसः कथायां कथनीयोरो विक्रमस्य मदुद्विषः नूनं दैवेन विगता ये चाच्युतकथासुधां हित्वा शृण्वन्त्यसद्गाताः पुरीशमिव विड्भुजः दक्षिणेन पथार्यं नः पितृलोकं व्रजन्ति ते
प्रजामनुप्रजायन्ते श्मशानान्दक्रियाकृतः ततस्ते क्षीणसुकृताः पुनर्लोकमिमं सति पतन्ति विवशा देवैः सद्यो विभ्रंशितोदयाः तस्मात् त्वं सर्वभावेन भजस्व परमेष्टिनं तद्गुणाश्रयया भक्त्या भजनीयपदाम्बुजं वासुदेवे भगवती भक्तियोगप्रयोजितः जनयत्याशु वैराग्यं ज्ञानं यद्ब्रह्मदर्शनम् यदास्य चित्तमर्थेषु समेष्विन्द्रियवृत्तिभिः न विगृह्णाति वैषम्यं प्रियम् अप्रियमित्युत सतदैवात्मनात्मानं निस्सङ्गं समदर्शनं हेयोपादेयरहितम् आरूढं पदमीक्षते ज्ञानमात्रं परं ब्रह्म परमात्मेश्वरः पुमान् दृश्यादिभिः पृथग्भावैः भगवान् एक ईयते एतावानेव योगेन समग्रेणेह योगिनः युज्यतेऽभिमतो ह्यर्थो यदसङ्गस्तु कृत्स्नशः ज्ञानमेकं पराचीनैरिन्द्रियैर्ब्रह्मनिर्गुणम् अवभात्यर्थरूपेण भ्रान्त्या शब्दादिधर्मिणा यथा महानहं रूपस्त्रिवृत्पञ्चविधस्वराट् एकादशविधस्तस्य वपुरण्डं जगत्यतः एतद्वै श्रद्धया भक्त्या योगाभ्यासेन नित्यशः समाहितात्मा निस्सङ्गो विरक्त्या परिपश्यति इत्येतत्कथितं गुर्वी ज्ञानं तद्ब्रह्मदर्शनं येनानुबुध्यते तत्त्वं प्रकृतेः पुरुषस्य च ज्ञानयोगश्च मन्निष्ठो नैर्गुण्यो भक्तिलक्षणः द्वयोः अप्येक एवार्थो भगवच्छब्दलक्षणः यतेन्द्रियैः पृथग्द्वारैरर्थो बहुगुणाश्रयः एको नानेयते तद्वद्भगवान् शास्त्रवत्मभिः क्रियया क्रतुभिर्दानैस्तपस्वाध्यायमर्षणैः आत्मेन्द्रियजयेनापि सन्न्यासेन च कर्मणां योगेन विविधाङ्गेन भक्तियोगेन चैव हि धर्मेणोभयचिह्नेन यः प्रवृत्तिनिवृत्तिमान् आत्मतत्त्वावबोधेन वैराग्येन दृढेन च ईयते भगवान् येभिः सगुणो निर्गुणस्वदृक् प्रावोचं भक्तियोगस्य स्वरूपं ते चतुर्विधं कालस्य चाव्यक्तगतेर्योऽन्तर्धावति जन्तुषु जीवस्य संसृतेर्बह्वेरविद्याकर्मनिर्मिताः यास्वङ्गप्रविशन्नात्मा न वेद गतिमात्मनः नैतत्खलायोपदिशे नाविनीताय कर्हि चेत् न स्तब्धाय न भिन्नाय नैव धर्मध्वजाय च न लोलुपायोपतिष्येन गृहारूढचेतसे न भक्ताय च मे जातो न मद्भक्तद्विषामपि श्रद्धदानाय भक्ताय विनीतायानसूयवे भूतेषु कृतमैत्राय शुश्रूषाभिरताय च बहिर्जातविरागाय शान्तचित्ताय धीयतां निर्मत्सराय शुचये यस्याहं प्रेयसां प्रियः ययुधं शृणुयादम्ब श्रद्धया पुरुषः सकृत् यो वाभिदत्ते मच्चित्तः सह्येदि पदवीं च मे इति श्रीमद्भागवते महापुराणे
पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलोपाख्याने 32. हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।